श्रीमद् वाल्मीकि रामायणं बालकाण्डं चतुस्सप्ततितमः सर्गः। विश्वामित्रो जनकदशरथावापृच्छ्य स्वाश्रमं जगाम। ग्राहितपारिचघको दशरथोऽपि द्वारकैः समम् अयोध्यां प्रतस्थे। मार्गे जात दुःशकुनो दशरथो वसिष्ठं प्रति तत्फलं पप्रच्छ। उपस्थितमपि भयमचिरेणैवोपशमयिष्यतीति वसिष्ठः आश्वासयति। तावत्स्कन्धे परशुमासज्य क्रोधनो जामदग्न्यः प्रादुरास वसिष्ठादयो ऋषिगणास् समपूजयन्। अत रात्र्यांवतीतायां विश्वामित्रो महामुनिः आपृष्ट्वा तौ च राजानौ जगामोतरपर्वतम्। विश्वामित्रे गते राजा वैदेहं मिथिलाधिपम्। आपृष्ट्वैव जगमाशु राजा दशरथः पुरीं। गच्छन्तं तं तु राजानम् अन्वगच्छन्नराधिपः। अथ राजा विदेहानां ददौ कन्याधनं बहु। गवां शतसहस्राणि बहूनि मिथिलेश्वरः। कम्बलानां च मुख्यानां क्षौमान् कोट्यम्भराणि च। हस्त्यश्वरथपादातं दिव्यरूपं स्वलङ्कृतं। ददौ कन्या शतं तासां दासी दासमनुत्तमम्। हिरण्यस्य सुवर्णस्य मुक्तानां विद्रुमस्य च। ददौ राजा सुसंहृष्ट कन्याधनमनुत्तमम्। दत्त्वा बहुविधं राजा समनुज्ञाप्य पार्थिवम्। प्रविवेश स्वनिलयं मिथिला मिथिलेश्वरः। राजाप्ययोध्याधिपतिः सगपुत्रैः महात्मभिः। ऋषीन् सर्वान् पुरस्कृत्य जगाम सबलानुगः। गच्छन्तं तु नरव्याघ्रं संशिसङ्घं राघवम्। घोरास्तु पक्षिणो वाचो व्याहरन्ति समन्ततः। भौमाश्चैव मृगा सर्वे गच्छन्ति स्म प्रदक्षिणम्। तान् दृष्ट्वा राजशार्दूलो वसिष्ठं पर्यपृच्छत। असौम्या पक्षिणो घोरा मृगाश्चापि प्रदक्षिणाः। किमिदं हृदयोत्कम्पी मनो मम विषीदति। राज्ञो दशरथस्यैतत् श्रुत्वा वाक्यं महान् ऋषिः। उवाच मधुरां वाणीं श्रूयतामस्य यत्फलम्। उपस्थितं भयं घोरं दिव्यं पक्षिमुखाच्युतम्। मृगा प्रशमयन्त्येते सन्तापस्त्यज्यतामयम्। तेषां संवदतां तत्र वायुप्रादुर्बभूवः। कम्पयन् मेदिनीं सर्वां पातयंश्च महाद्रुमान्। तपसा संवृतः सूर्यः सर्वे नावादिशुर्दिशः। भस्मनाचावृतं सर्वं सम्मूढमिव तद्बलं। वसिष्ठ ऋषयश्चान्ये राजा च ससुतस्तदा। ससंज्ञा इव तत्रासन् सर्वमन्याद्विचेतनं। तस्मिन् तमसि घोरे तु भस्मच्छन्नेव सा चमूः। ददश भीमसङ्काशं जटामण्डलधारिणं। भार्गवं जामदग्नेयं राजा राजविमर्दनं। कैलासमिव दुर्धर्षं कालाग्निमिव दुःसहं। ज्वलन्तमिव तेजोभिर्दुर्निरीक्ष्यं पृथग्जनैः। स्कन्दे चासंज्य परशुं धनुर्विद्युद् गणोपमं। प्रगृह्य शरमुग्रं च त्रिपुरघ्नं यथा शिवं। तं दृष्ट्वा भीमसङ्काशं ज्वलन्तमिव पावकं। वसिष्ठप्रमुखा विप्रा
जप होम परायणाः संगता मुनयः सर्वे संजजल पुरतो मितः कच्चित् पितृवधामर्षी क्षत्रं नोत्सादयिष्यति पूर्वं क्षत्रवधं कृत्वा गतमन्युर्गतज्वरः शास्त्रयोत्सादनं भूयो न कल्वस्य चिकीर्षितम् एवमुक्त्वाध्यमादाय भार्गवं भीमदर्शनं ऋषयो राम रामेति मधुरं वाक्यमब्रुवन् प्रतिगृह्यतु तां पूजां ऋषी धत्तां प्रतापवान् रामं दशरथिं रामो जामदग्न्योऽभ्यभाषत इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे चतुःसप्ततितमः सर्गः।